अथ पार्वती कवचम् श्रीशिव उवाच देव प्रवक्ष्यामि अप्रकाश्यं महीतले श्रित्वा पतित्वा कवचं सर्वसिद्धिमवाप्नुयात् पार्वतीमस्तकं पातु कपालं जगदम्बिका कपालञ्चापि गण्डञ्च दुर्गा पातु महेश्वरी विश्वेश्वरीं सदा पातु उत्सवञ्च शिवसुन्दरी करणो नारायणी पातु मुखं नीलसरस्वती कण्ठं मे विजया पातु वक्ष्यमूलं शिवप्रिया नाभिदेशं जगद्धात्री जगदानन्दवल्लभा हृदयं चण्डिका पातु बाहु परमं देवता केशाञ्च पञ्चमी विद्या शभायां पातु भैरवी नित्यानन्दयसः पातु लिङ्गं लिङ्गेश्वरी सदा भवानी पातु मे पुत्रं पत्नीं मे पातु दक्षजा कामाख्या देहकमलं पातु नित्यं नभोगतम् नित्यं पातु मे जठरं शिवा वह्निजाया सदा यज्ञं पातु कर्मसधा पुनः प्राप्ति अरण्ये विज्ने पातु दुर्गा देवी रडे वने जले पातु जगन्माता देवी त्रिभुवनेश्वरी इत्येवं कवचं देवी दुर्गेयं राजमोहनं जपे मात्रं शितितले वश्यं यातिमहीपतिः पूजया वरया भक्त्या क्रिया चो विना शिवे केवलं जपमात्रेण सिध्यत्येव न संशयः